शिवे शृङ्गारार्द्रा ददितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखीषु स्मेराते मयि जननी दृष्टिः सकरुणा। गते कर्णाभ्यर्णं गरुत इव पक्ष्माणि दधति पुरां भेतुश्चित्तप्रशमरसवेद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोत्तंस कलिके तव कर्णाकृष्टस्मरशरविलासं कलयतः। विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्र त्रितयमिदमीशानदयिते पुनः स्रष्टुं देवान् द्रुहिण हरिरुद्राणुपरतान् रजःसत्त्वं बिभ्रतम इति गुणानां त्रयमिव। पवित्रीकर्तुन्नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैररुणधवलश्याम रुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानामुपनयसि सम्भेदमनघम्। निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये त्वदुन्मेषाज्जातं जगदितमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः।